जीवातस्समे दीर्घायुतस्समे मित्रसमे सुखं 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 सुखासमे सुखसमे। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यकुटोतिषदे नमः। नमस्ते सुधन्वने बाहुभ्यामृते नमः। या दैतस्य शिवं बभूव ते नमः। शिवातरव्याजातरथगानोर्गमृग या ते रुद्रशिवातनोरघोरापापनाशिनी त्रिगानस्तनुवासन्तमजागृतं राविकाकषीः यामिसन्दृशन्तः शिवाङ्गिरस्रतां पुरमाहिगुं देवपुरुषं जगते शिवेन वचसा स्वागिरिसाच्छावधामसि यथा न सर्वविक्षगते समना असत्। अद्यवोसतति भक्ता प्रथमो दैव्यो विषके अहीगस्य सर्वाः ब्रह्मणं सर्वाः श्रीगातधान्यः असव्यस्ताम्रो अरुणधमपुरुषमङ्गलः ये चेमागं रुद्रादितो दक्षिश्रुतासकस्ततो वै शापभेन धीमहि असव्योसत्पतिनीरग्रीवोयोहितः उदैनं गोपा अत्र उदैनं विश्वाभूतानि रक्षमविनाशिनः। नमोऽस्तु नीलग्रीवायषकसराक्षाय नैरुषे अथो ये अस्य सत्त्वामहंसे देवतरं नमः। प्रमुञ्चधन्वनसंवयोरात्मनियोज्या याश्च तैरस्तविषमपराता भगवोपत अवतत्यधनुस्तपुंसकसराक्षते पदे निषेधि सल्यानामुका शिवोन समना भव युज्यजनः अनेयतं नस्येष महापुरसनगतिः या ते हेतुमेरुस्तमहस्यद्भूवते नमः। तकास्मान् विश्वदत्तमविस्मयामधिध्वज। नमस्ते अस्वादिभागानाथता भाभ्यामुदते नमो बाहुभ्यां तव परिते धर्मणो हेतरश्वणस्य विश्वतः अथो वीषुभिस्तवादयस्मन्निदेहितम्। नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरां तकाय कालाग्नि कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे नान्ये नमो नमो वृक्षेभ्यो हरिकेभ्यर्थसूरां नमो नमः सस्मिन्दराय यक्षिषीमदेवधीनां पदये नमो नमः बभ्लुषाय व्याजनेन्नानां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो भुवत्तेतीर्गतां पदये नमो नमो रुद्रागाविकाव्ये क्षेत्राणां पदये नमो नमः सूताय हंस्याय यवनानां पदये नमो नमो रोहिताय स्तपदये वृक्षाणां पदये नमो नमो मन्त्रमेवानदाय वृक्षाणां पदये नमो नमो उपमन्तके वारिवस्त्रताय औषधीनां पदये नमो नमो उच्चैर्घोषाय क्रन्दकदेवत्सीनां पदये नमो नमः कृष्णदीपागधावते सत्त्वनां पदये नमः। नमः सहमानाजन व्याधिनः व्याधिनीनां पदये नमो नमः सकुभाय शङ्कनेः स्तेनानां पदये नमो नमो निषङ्गिने श्रीमते तस्कराणां पदये नमो नमो वञ्चते परिवञ्चतेस्तायूनां पदये नमो नमो निचेरदेवतरायारण्यानां पदये नमो नमः काविज्योतिकाविंसद्यो पुष्टानां पदये नमो नमः श्रीमद्भ्रवणपञ्चापुष्टग्रन्थानां पदये नमो नमो विष्णीशिने गिरिचराजपुलिंसानां पदये नमो नमः विष्णुभ्यो धन्वादिभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदानेभ्यश्च वो नमो नमः आगच्छद्भ्यो विदुभ्यश्च वो नमो नमोऽस्यभ्यश्च वो नमो नमः आसीनेभ्यश्च गानेभ्यश्च वो नमो नमः सुभद्भ्यो लाभ्यश्च वो नमो नमः सिद्धभ्यो धावभ्यश्च वो नमो नमः स्वभाभ्यश्च भावदिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विरिध्यन्तेभ्यश्च वो नमो नमः भुवनाभ्यश्च महीभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्याक्षुर्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रभ्यश्च वो नमो नमः तक्षभ्यो पतकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जुष्टेभ्यो निषादेभ्यश्च वो नमो नमः विषभ्यो धन्वकृभ्यश्च वो नमो नमो मगयभ्यश्च वो नमो नमः स्वभ्यस्तपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाश्रीकण्ठाय नमः कवर्धने च गुप्तकेशाय नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च विष्टाय च नमो नीरुष्टमाय च शमते च नमो ह्रस्वाय च वामनाय च नमो प्रजते च वृहीयते च नमो वर्गासमर्पणे च नमो अग्र्याय च प्रथमाय च नमः आशवे चाचराय च नमः शीघ्र्याय च शीघ्र्याय च नमो ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो निगम्याय च बुधन्याय च नमः सौभ्याय च दध्याय च नमो याम्याय च दक्षेम्याय च नमो वर्याय च कल्याय च नमः श्लोक्याय च सान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च असर्थाय च नमः सूराय च विन्दते च नमो वर्मिणे च रोदिने च नमो बिल्मणे च कवचिने च नमः श्रुताय च श्रुतसेनाय च। नमो दध्यागताः अज्ञाय नमो दर्शवे तत्रमताय नमो धूपाय तत्रहिताय नमो निषङ्गनेशे धर्मदे धर्मस्तीक्ष्णेतवे छायुदिने नमस्त्वादिभागधृतन्वने धर्मश्रुत्याय धर्मत्याय धर्मपाठ्याय च नित्याय धर्मसूत्याय धरस्याय नमो नाभ्याय विलङ्काय मुकुत्याय च सत्याय नमो वर्ष्याय च वर्ष्याय नमो मेध्याय च विद्राय च विद्रियाय च सत्याय नमो वाप्त्याय च रेष्म्याय नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्बराय च अरुणाय च नमः शङ्काय च पशुपतये च नमो उग्राय च भीमाय च नमो उग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे तमयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमस्तीर्त्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः तार्याय च लाभ्याय च नमः सृष्ट्याय च सैन्याय च नमस्ति कत्याय च प्रवाह्याय च नमः इरिण्याय च प्रपत्याय च नमः हिगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तके च नमो गोष्ठ्याय विधृत्याय च नमः च गेत्याय च नमः कार्तिकाय च कल्परक्षाय च नमो हृदयाय च वेश्याय च नमः पादं सव्याय च रस्याय च नमः सृष्ट्याय च हरित्याय च नमो औलोक्याय च औलोक्याय च नमो ऊर्ध्याय च शून्याय च नमः परम्याय च नृत्याय च नमो प्रवर्माणाय च साभिघ्नते च नमः खिलते च प्रस्थिते च नमो अस्थिकेभ्यो देवानां नमो दुक्षीणके द्वारमो विचिन्वक्ये द्वारमानजाते द्वारमहामिवक्येभ्यः ग्राहते अन्तरस्परेतरग्रणेरलोहित येषां पुरुषाणां येषां मधूनां देर्मा रोमो येषां किञ्चनामवते याते तत्र शिवा तनो शिवा विश्वाहवे सजी शिवा रुद्रस्तवे सजीतगानमदीवते इमागुं मृतरागतपतेकवर्जनेः षट्धीराजप्रभरामहे मतिं यथा नस्तमसद्दिवदैकपुष्पदेवस्तं पृष्ठङ्ग्रामे अस्ति मृणादुरम् मृडानो रुद्रवदनो मेस्वदीक्षयद्धीरायमसा विधेमते यच्छं जगवत्समरागते मानो महान्तमतमानोर्भटं मानवृक्षन्तमतमानवक्षितं मानोवधिष्ठितरं मोदमातरं प्रजामानस्तनवोर्गरीरुतः मानस्तोकेतन येमानः वीरान्मानो रुद्रभानिशोपतिरविश्वन्तवमनसा विधेमते आराप्ते गोघनवधपूर्वदक्षिणेक्षकद्धीरागसन्नमस्मेते अस्तु रक्षासनो अधिशदेव भ्रूक्षितासनकर्णयच्छदिवरोहाः सुहिसुसङ्गस्तशयुवानं मृगन्न विभोऽस्मोग्रं विडातिरुद्रेरद्रस्तमानो अन्यन्ते अस्ममेवं दुषेणाः परिणो रुद्रश्च हेतरवृणश्च परिद्वेषस्य दुर्मतिरघायोः अवस्थिरा मगवद्धस्रश्वनेभ्यः नैरुष्टमशमतमशिवोणसमनाभग परमे वृक्ष आयुधं निधाय तत्सिंहसानः सर्विनाकविप्रदातरि विगिरविरोध नमस्ते अस्तु भगवः यास्ते सहस्र।